ओम नित्यं नमस्कृत्य सुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीं विरच्यते। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र हलन्तपुल्लिङ्गप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र 48 पाठः गतपाठः प्रवृत्तः। अस्मिन् पाठे तत्र युष्मदस्मदशब्दयोः विषये यः विचारः प्रचलति, नाम अनयोः समासे तत्रापि विशिष्य गौणत्वे सति के विधयः नाम कासु कासु विभक्तिषु के विधयः प्रवर्तन्ते इत्येतस्मिन् विषये तत्र अस्माभिः विचार्यमाणं वर्तते। तत्र आदौ तावत् समस्यमाने द्व्येकत्ववाचिनी युष्मदस्मदी समासार्थः अन्यसंख्यश्चेत् युवावौ त्वमावपि इति प्रथमः श्लोकः विगतपाठे यः आरब्धः, अस्य व्याख्यानावसरे तत्र व्याख्यायां तत्र पंक्तिः पठिता। इति युवाम् आवां वा अतिक्रान्तः अतिक्रान्तौ अतिक्रान्ताः इति विग्रहे युष्मदस्मदोः एकवचने बहुवचने च प्रत्यये परे युवावौ न स्याताम् इति अव्याप्तिः स्यात् इत्यर्थः इति तत्र अस्माभिः पठितं। ततः तत्र नाम श्लोकस्य अर्थः तु अस्माभिः विगतपाठे एव दृष्टप्राय एव। तदनन्तरम् अग्रिमः श्लोकः अपि तत्र पठितः। नाम सुजस्ङेङस्सु परतः आदेशाः स्युः तदैव ते त्वाहौ यूयवयौ तुभ्यमह्यौ तव ममाविति इति अग्रिमः श्लोकः पठितः। तस्य अर्थः दृष्टः। एतत् त्वाहौसौ यूयवयौजसि तुभ्यमह्यौ ङै इति सुजसङेङस्सु ये आदेशाः विहिताः ते अतियुष्मद् अत्यस्मदशब्दाभ्याम् एकद्विबह्वर्थवृत्तित्वेऽपि स्युः इति तत्र दृष्टं। तर्हि तत्र अस्य एव श्लोकस्य स्पष्टतापरकं श्लोकं वयम् अग्रिममपि पठितवन्तः। तत्र उक्तम् एते परत्वात् बाधन्ते युवावौ विषये स्वके। नाम वाहौ नाम एतद् ये युवावौ द्विवचने इत्यादयः ये विधयः वर्तन्ते, एते परत्वात् प्रबाध्य नैव युवावौ द्विवचने त्वमावेकवचने इत्यत्र युवावौ द्विवचने इति यद् विधानं वर्तते तद्विधानं त्वाहौसौ यूयवयौजसि तुभ्यमह्यौ ङै तव ममावेकवचने तव ममङसि इति एभिः विधिभिः परत्वात् बाध्यते। कः विधिः? युवावौ द्विवचने। त्वमावेकवचने तु तत्र परत्वं भजते एतद्विधिः चतुष्टयस्य अपेक्षया। अतः तस्य तु पूर्वविप्रतिषेधेन अत्र बाधः भवति। नाम पूर्वपरयोः पूर्वशास्त्राणि इमानि यानि भवन्ति तेषामेव अत्र प्राबल्यं भवति इति चापि तत्र अस्माभिः पठितं। ततः तत्र अग्रे
चतुर्थः अन्तिमः श्लोकः च अस्माभिः अत्र पठ्यमानः आसीत्। द्व्येकसङ्ख्यः समासार्थः बह्वर्थे युष्मदस्मदि त्वयोः अद्व्येकतार्थत्वात् न युवावौ त्वमौ च न इति पठ्यमानं वर्तते अस्माभिः। तत्र अस्य श्लोकस्य अर्थः अस्माभिः व्याख्यायाम् इत्थं पठितुमारब्धः। गतपाठस्य अन्ते व्याख्यायाः इमाः पङ्क्तयः च तत्र इत्थं पठिताः। यदा युष्मान् अस्मान् वा अतिक्रान्तौ अतिक्रान्तः इति विग्रहे समासे सति द्वित्वैकत्वविशिष्टः समासार्थः समासस्य मुख्यविशेष्यभूतः युष्मदस्मदी तु बह्वर्थके तदा युवावौ त्वमौ जनस्तः एतो आदेशो न भवतः तयोः युष्मदस्मदोः द्वित्वैकत्वविशिष्टार्थकत्वाभावात् इति। एवं खलु? नाम युष्मत्शब्दः अस्मत्शब्दः च यः वर्तते इत्यनयोः द्वयोः द्वित्वैकत्वविशिष्टार्थकत्वं न भवति। तदा तु तेषां बहुत्वं वर्तते। यतोहि बह्वर्थत्वविषये एषा चर्चा क्रियमाणा वर्तते। द्व्येकसङ्ख्यासमासार्थः बह्वर्थे युष्मदस्मदी इति। एवं खलु? ततः तत्र एवं रीत्या प्रकृते पठित्वा श्लोकस्य उत्तरार्धं यद् वर्तते तद्विषये अस्माभिः किञ्चित् यद्यपि सः अपि विषयः पठितः एव, परन्तु तत्र व्याख्यायाम् इतोपि यः विचारः उच्यमानः वर्तते सः अधुना पठनीयः वर्तते। ततः तत्र एतावान् विषयः अस्माभिः गते पाठे पठितः। नाम इतः अग्रे अग्रिमः पाठः आरब्धः भवति। हलन्तपुल्लिङ्गप्रकरणस्य अस्य 18 पाठः तत्र अधुना आरब्धो भवति। 18 पाठे अस्मिन् तत्र अग्रे वयं व्याख्याम् अनुसरामः। तत्र उक्तं द्विवचने एकवचने च प्रत्यये परतः द्विवचनसंज्ञकः एकवचनसंज्ञकः प्रत्ययः यदा परतः भवति इत्यर्थाश्रयणे तत्र अतिव्याप्तिः स्यात् इत्यर्थः। एवं खलु? नाम यत्र तु युष्मच्छब्दः अस्मच्छब्दः च बह्वर्थकः वर्तते क्व समासे वा न वा? परन्तु तत्र समासार्थः द्विवचने द्वित्ववाचकः विवक्षितः अथवा एकत्ववाचकः विवक्षितः, परन्तु युष्मदस्मद् शब्दः यः विग्रहे प्रयुक्तः सः बह्वर्थकः वर्तते। अतः तत्रापि युवाव इत्यनयोः आदेशयोः किञ्च ततः त्वमावेकवचने त्वम इत्यनयोः च आदेशयोः अनपेक्षिता प्रवृत्तिः नाम अनिष्टा प्रवृत्तिः भविष्यति या तु नापेक्ष्यते। एवं खलु? तदनुसारं यथा यथा उदाहरणानि अग्रे उपस्थितानि भविष्यन्ति तेषु तेषु उदाहरणेषु सः विषयः स्पष्टतां यास्यति। सा अतिव्याप्तिः वर्तते। अतः तस्याः परिहारार्थमेव तत्र द्वित्वैकत्वार्थवाचकत्वं
द्विवचनम् एकवचनम् इत्यस्य स्वीकृतं। क्व युवावौ द्विवचने इत्यत्र त्वमाव् एकवचने इत्यत्र। तत्र द्विवचनम् इत्यनेन द्विवचनसंज्ञकः प्रत्ययः, एकवचनम् इत्यनेन च एकवचनसंज्ञकः प्रत्ययः इत्येवम् अर्थस्वीकारे तु तत्र क्वचित् अव्याप्तिदोषाः वर्तन्ते, क्वचित् अतिव्याप्तिदोषाः वर्तन्ते, परन्तु क्व समासे, समासप्रसङ्गे। सम्यक्। लक्ष्याणां किञ्चित् निर्दर्शनम् आरम्भे कृतं, विस्तरेण तानि लक्ष्याणि अग्रे वक्ष्यन्ते। तदा तत्तत् लक्ष्यं वीक्ष्य अस्माभिः एतत् श्लोकचतुष्टये ये नियमाः उक्ताः, ये सिद्धान्ताः अत्र प्रतिपादिताः सन्ति, एतेषां सिद्धान्तानां विषये अपि अस्माभिः तत्र पठनीयं भविष्यति। नाम एतान् विषयान् स्मृत्वा अस्माभिः अग्रे गन्तव्यं भविष्यति लक्ष्येषु पुनः। लक्ष्येषु पुनः एते प्रतिश्लोकं ये सिद्धान्ताः उक्ताः सन्ति तान् स्वीकृत्य वयम् अग्रे गच्छामः। तदा एव एतेषां श्लोकानाम् इतोपि दार्ढ्यम् उदाहरणमुखेन अस्माकं सविधे, अस्माकं बुद्धौ उपस्थितं भविष्यति। एवं खलु। अन्यथा इदं न शक्यं स्यात्। अवगमनम् आसां कारिकाणाम् अथवा श्लोकानां पूर्णतया न शक्यं स्यात्। वस्तुतः सर्वत्र तथैव भवति। सूत्रम् अस्ति, यावता उदाहरणं न ज्ञातं तावता तस्य स्पष्टता न भवति। परन्तु प्रकृते युष्मत्शब्दविषये अस्मत्शब्दविषये अस्माभिः उदाहरणानि एव न दृष्टानि इति न सन्ति। समासगत उदाहरणानि पूर्णतया न दृष्टानि स्युः इति सत्यम् अङ्गीकर्तुं शक्यते। क्वचित् किञ्चित्, यथा परमत्वं, परमाहम्, अतित्वम्, अत्यहम् इत्यादीनि किञ्चित् सामान्येन दृष्टानि सन्ति। अतः तदत्र पूर्वज्ञानं पुरस्कृत्य, नाम युष्मदस्मत्शब्दविषये यावत् पूर्वज्ञानम् अस्माकं वर्तते तत्पूर्वज्ञानं पुरस्कृत्य अस्माभिः अत्र समन्वयनं कर्तुं शक्यते। नाम सामान्येन नियमाः एते वर्तन्ते, सिद्धान्तः इत्थम् अत्र स्वीकृत्य प्रतिपाद्यमानः वर्तते इति काचित् प्राक्कल्पना आगच्छति। उदाहरणानि यदा द्रक्ष्यामः, उदाहरणानां दर्शनानन्तरम् अत्र पूर्णतया स्पष्टता अस्माकं भविष्यति। अस्तु, अग्रे कथयति। अत्र प्रत्ययोत्तरपदयोश्च इति सूत्रे भाष्ये, नाम इदानीं भाष्ये किम् उक्तं वर्तते इति अग्रे उच्यमानं वर्तते। अतः यावत् शक्यम् एतत् शृणुमः। अन्यथा ग्रन्थकारस्य श्लोकचतुष्टयेन यः अभिप्रायः वर्तते सः तु अस्माभिः श्रुतः एव। नाम मूले उक्तः अभिप्रायः तु श्रुतः एव। कदाचित् अवगतः अपि स्यात्, परन्तु पूर्णतया अवगमनम् उदाहरणानां दर्शनात् परमेव लप्स्यते। एवं खलु। अपि च तत्र तन्नाम अधुना यः विचारः सः तु महाभाष्यग्रन्थस्थः भवति। नाम एतादृश अर्थकरणे क्व युवावौ द्विवचने इत्यत्र द्विवचनसंज्ञकप्रत्ययार्थः न, परन्तु द्वित्ववाचकत्वं युष्मत्शब्दस्य गृह्यते यदा इति एतादृशः अर्थः। एवमेव त्वमावेकवचने इत्यत्र एकवचनद्वारा च तादृशः यः अर्थः स्वीक्रियते, तत्र किमपि विनिगमकं ज्ञापकं वा अथवा उद्ग्रन्थस्य सम्मतिः वा अथवा ऋषीणां किमपि इङ्गितं तत्र अस्ति वा इत्येतस्मिन् विषये चर्चा क्रियते, परन्तु उद्ग्रन्थेषु क्रियते, महाभाष्यादिषु। अतः तत्र किम् अत्र उक्तं वर्तते इति किञ्चित् इदानीं व्याख्याता अस्माकं पुरतः तद् उपस्थापयन् अस्ति। एवं किल। अपि च मया आरम्भे प्रायः दोषवशात् संख्या अन्या उक्ता। अयं पाठः अस्माकं
गतपाठः अस्माकम् 48 पाठः प्रवृत्तः। अयं तु पाठः अस्माकम् ऊनपञ्चाशः पाठः वर्तते। मया प्रकरणान्तरस्य सङ्ख्या उक्ता, तां संख्यामत्र परिष्कुर्मः। अतः अस्य प्रकरणस्य ऊनपञ्चाशः पाठः अधुना अस्माकं क्रमे आरब्धो वर्तते। अस्तु, कथयति अत्र प्रत्ययोत्तरपदयोश्च इति सूत्रे भाष्ये त्रिचतुर्युष्मदस्मद्ग्रहणेषु अर्थग्रहणम् इति वार्तिकव्याख्यावसरे युवावौ द्विवचने त्वमावेकवचने इत्यत्र द्विवचनैकवचनशब्दयोः यौगिकत्वाश्रयणम् उपक्षिप्य युवाम् आवां वा अतिक्रान्तः अतिक्रान्तौ अतिक्रान्ता इति विग्रहान् प्रदर्श्य त्वां मां वा अतिक्रान्तः अतिक्रान्तौ अतिक्रान्ता इति च विग्रहान् प्रदर्श्य अतियुष्मद् अत्यस्मद् शब्दयोः सूजसञ्ज्ञेङ्स्भ्यः अन्यत्र सर्वासु विभक्तिषु एकदविवचनबहुवचनेषु सर्वत्र युवावादेशौ त्वमादेशौ च उदाहृत्य प्रदर्शितम्। नाम भोः, इदं सर्वं मया स्वातन्त्र्येण न कल्प्यते। मया नाम कौमुदिग्रन्थकारेण। एतत्तु मुनित्रयं नमस्कृत्य तेषाम् उक्तीः समालोड्य एव अत्र मया सर्वमपि उच्यमानं वर्तते इति। तत्र उदाहृत्य प्रदर्शितौ अग्रे कथयति सुजसञ्ज्ञेङ्सु तु त्वाहौ यूयवयौ तुभ्यमह्यौ तव ममौ इत्येते एव आदेशाः उदाहृताः। अग्रे तदिदं श्लोकचतुष्टयेन सङ्गृहीतम् इति। चतुर्भिः श्लोकैः प्रकृते भाष्य प्रत्ययोत्तरपदयोश्चेत्यत्र भाष्यवार्तिकसमये भाष्यवार्तिकसन्दर्भे तत्र सर्वमपि विवरणं युष्मदस्मदशब्दयोः सैद्धान्तिकं यदुक्तं यदाम् अत्र यौगिकत्वं स्वीकर्तव्यं, प्रत्ययार्थः न स्वीकर्तव्यः इति ततः एव सङ्गृह्य अत्र श्लोकचतुष्टयेन प्रतिपादितं वर्तते। एतत् श्लोकचतुष्टयं तु कौमुदीकारेण एव रचितं वर्तते, परन्तु सारल्यदृष्ट्या भाष्यस्य महानपि सिद्धान्तः प्रकृते श्लोके निवेशितः वर्तते, श्लोकचतुष्टये निवेशितः वर्तते इति कश्चन तत्र विशेषः वर्तते। एवं खलु। अग्रे कथयति तदिदानीं तत्प्रपञ्चनपरभाष्यानुसारेण उदाहृत्य प्रदर्शयति। भाष्ये यथा यथा उक्तं वर्तते, भाष्ये यथा यथा सिद्धान्ताः उक्ताः वर्तन्ते, ततः बहिः न अगत्वा प्रकृते श्लोकचतुष्टयेन सरलतया ते सिद्धान्ताः ये उक्ताः तान् उदाहृत्य प्रदर्शयति, नाम उदाहृत्य कथयति इति। किं कथयति? त्वां मां वा अतिक्रान्त इत्यादिना। तर्हि वस्तुतः भाष्यस्य उक्तः विषयः अपि तथा क्लेशाय नास्ति, यतोहि अस्माभिः श्लोकानाम् अवगमने श्रमः विहितः पूर्वम्। अपि च युष्मदस्मदशब्दयोः विषये सर्वापि व्यवस्था एतावता पठिता, सा च व्यवस्था समग्रा अपि अस्माकं बुद्धौ अस्ति। अतः प्रकृते अमीषां श्लोकानाम् अवगमने अस्माकं यावान् आयासः प्रवृत्तः तावदेव सौकर्यं तत्र भाष्यस्य सिद्धान्तस्य अपि अवगमने नूनमेव भवति।
एवं खलु। अस्तु, तर्हि इदानीम् उदाहरणानि अस्माभिः वर्तन्ते द्रष्टव्यानि क्रमशः। अपि च श्लोकचतुष्टये यः सिद्धान्तः उक्तः अथवा तदेव भाष्ये वा यः सिद्धान्तः उक्तः तञ्च सिद्धान्तमादाय वयम् अग्रे गच्छामः। श्लोकचतुष्टये सिद्धान्तः नाम भाष्य उक्तः सिद्धान्तः एव। किञ्च एते सर्वे सिद्धान्तः काशिकायामपि सन्ति। भट्टोजीदीक्षितेन एव इदं नूतनं कार्यं कृतं, भाष्यसङ्कलनं सरलतया उपस्थापितम् इति अत्यधिकस्य स्वाभिमानस्य विषयोऽपि नास्ति। यतोहि सः चतुरः आदौ काशिकां सम्यक् अधीत्य आगच्छति। सम्यक् सः साक्षात् महाभाष्यमेव गृहीतवान् इति किं सर्वात्मना वक्तुं न शक्नुमः। तस्य काले काशिकाग्रन्थः आसीत् इति तस्य ग्रन्थं दृष्ट्वा एव ज्ञायते। ततः परं सः महाभाष्यमपि सम्यक् दृष्ट्वा सर्वमालोड्य आं काशिकाकारेण इत्थम् उक्तं तत् सम्यक् अस्ति वा न वा, तदनन्तरं श्लोकान् रचयित्वा अत्र कौमुद्यामपि एतं विषयम् उपस्थापयति। स्वाभिमानस्य विषयः नाम इदं सर्वात्मना नूतनं कार्यं वर्तते इति न भ्रमणीयं तावदेव। तत्र मूले तु तावत् त्वां माम् अतिक्रान्तः इत्येव विग्रहः प्रदर्शितः वर्तते। सम्यक् अग्रे कथयति, व्याख्याता कथयति, अतिक्रान्तौ अतिक्रान्ताः इति अपि विग्रहयोः उपलक्षणम् इदम्। एवं खलु, यतोहि समासार्थः वर्तते। तर्हि समासार्थे प्रकृते यः विग्रहः कर्तव्यः तत्र त्वां मां वा अतिक्रान्तः नाम यः अतिक्रमणस्य कर्ता वर्तते सः एकोऽपि भवितुम् अर्हति, द्वौ अपि भवितुम् अर्हतः, बहवः अपि भवितुम् अर्हतः। यद्यपि एषा विग्रहावस्था, परन्तु मया समासार्थः इति कुतः उक्तम् इति चेत् समासः यः कर्तव्यः तस्य समासस्य विग्रहार्थम् अत्र अतिक्रान्तः अतिक्रान्तौ अतिक्रान्ताः इति एवं रीत्या अपि पदानि स्वीकर्तुं शक्यन्ते। त्वां माम् अतिक्रान्तः इति एकमेव पदम् इति तु न। एवं खलु, अत्र सर्वत्रापि तदेव अत्यादयः क्रान्ताद्यर्थे द्वितीयया इत्यनेन खलु भवति तत्र समासः, यस्य च सामान्यः परिचयः अस्माकम् अस्ति एव। अतिक्रान्तार्थे अति इति तत्र प्रादिः उपयुज्यते, किञ्च त्वां माम् इत्यत्र मूलशब्दः यः वर्तते अर्थात् युष्मद् अस्मत् इत्यस्य च तत्र उपस्थितिः भवति। एवं खलु कथयति व्याख्याता, विग्रहे इत्यनन्तरं रूपाणि वक्ष्यन्ते इति शेषः। मूले पश्यन्तु, त्वां मां वा अतिक्रान्तः इति विग्रहे रूपाणि वक्ष्यन्ते नाम इतः परम् अधुना मया श्लोकचतुष्टयेन ये सिद्धान्ताः उक्ताः तान् सिद्धान्तान् आश्रित्य रूपाणि उच्यन्ते इत्यस्ति। तर्हि अग्रे कथयति, सुजस् ङेङस्भ्यः अन्यत्र सर्वासु विभक्तिषु एकदद्विवचन बहुवचनेषु मपर्यन्तस्य त्वमावेव भवतः इति। एवं खलु, सुजस् ङेङस्भ्यः अन्यत्र, अस्तु एषः जस् इत्यादीनाम् अपि नाम सुप्रत्ययमपि स्वीकृतवान्, जस् इत्यपि स्वीकृतवान्। किञ्च तत्र कारिकायामपि पठितं खलु अस्माभिः, सुजस् ङेङस्सु परतः आदेशाः स्युः सदैवते त्वाहौ यूयवयौ तुभ्यमह्यौ तव ममाविधि इति। सर्वासु सुजस् ङस् इति एतेभ्यः अन्यत्र सर्वासु विभक्तिषु कति विभक्तयः एते सन्ति, सु जस्
सु प्रथमा एकवचनं, जस् इति तत्र प्रथमा बहुवचनं, ङे इति चतुर्थी एकवचनं, ङस् इति षष्ठी एकवचनम्। एतेभ्यः अन्यत्र सर्वासु विभक्तिषु एकदविवचनबहुवचनेषु एवं खलु एकवचने द्विवचने बहुवचने च मपर्यन्तस्य त्वमावेव भवतः एवं खलु मपर्यन्तस्य भागस्य त्व अपि च म एतौ भवतः कथयति अवशिष्टप्रक्रियास्तु केवलयुष्मदस्मदवज्ञेया नाम अवशिष्टा या तत्र प्रक्रिया वर्तते तत्सा प्रक्रिया तु युष्मदस्मत् शब्दवत् एव तत्र ज्ञेयाः अवशिष्टाः प्रक्रियाः तत्र परिवर्तनं नास्ति। अग्रे कथयति सुजस् ङेङस्सु तु त्वाहौ नाम सुप्रत्ययः जस् प्रत्ययः ङे प्रत्ययः ङस् प्रत्ययः यः वर्तते तत्र तु त्वाहौ नाम त्वाहौ सौ यूयवयौ जसि ततश्च तुभ्यं मह्यौ ङै तव ममौ ङसि इत्येते एव आदेशाः पूर्वविप्रतिषेधात् त्वमौ बाधित्वा भवन्ति। सम्यक्। ततश्च सुजस् ङेङस्सु केवलयुष्मद् अस्मद्वदेव रूपाणि इति निष्कर्षः। नाम सुप्रत्ययः यदा परतः भविष्यति अथवा जस् प्रत्ययः परतः भविष्यति ङे इति वा ङस् इति वा एते प्रत्ययाः यदा परतः भवन्ति तदा युष्मदस्मदशब्दयोः यथा रूपाणि अस्माभिः साधितानि तद्वद् एव अत्रापि रूपाणि भवन्ति इति निष्कर्षः। नाम एवं रीत्या तत्र ज्ञेयम् इति। तर्हि सर्वोऽपि सिद्धान्तः पुनः एकवारं सरलतया बोधितः, परन्तु अयं सिद्धान्तः कथं लब्धः इति तु श्लोकचतुष्टयमेव तत्र अस्माभिः पुनः द्रष्टव्यं। श्लोकचतुष्टयं च प्रमाणभूतम् अस्ति एव। कुतः? यतोहि भाष्ये तथा अत्र अर्थभेदकल्पनया इष्टसिद्धिः प्रदर्शिता वर्तते। अर्थभेदकल्पना नाम का? तदेव तत्र युवावौ द्विवचने त्वमावेकवचने इत्यत्र द्विवचने एकवचने इत्यनयोः प्रत्ययपरकत्वार्थम् अस्वीकृत्य द्वित्वैकार्थवाचकत्वं पुरस्कृत्य एव अत्र एतादृशं कार्यम् अथवा एतादृशः अर्थः तत्र अस्माभिः पठितो वर्तते इति भावः। सिद्धान्तितः वर्तते यः भाष्ये सः ज्ञातो वर्तते इति भावः। सम्यक्। इतः परं व्याख्याता बहु अग्रे गत्वा चर्चां मूले उक्तानि रूपाणि स्पृशन् अस्ति। अस्माभिः ततः पूर्वं मूले उक्तानि सर्वाणि यानि रूपाणि वर्तन्ते तानि रूपाणि साधनीयानि वर्तन्ते। इतोपि च श्लोकचतुष्टयसन्दर्भे अथवा अत्रत्यसिद्धान्तसन्दर्भे काचित् स्पष्टता अवशिष्टा स्यात् यदि तर्हि तस्यापि स्पष्टता तत्र प्राप्ता भविष्यति। समीचीनं। तर्हि तत्र तदेव उच्यते अतित्वम् अत्यहम् एवं खलु इति एकवचनमस्ति उभयत्रापि। नाम युगपत् शब्दद्वयमपि स्वीकृत्य वयं गमिष्यामः खलु अग्रे। अतः इदम् एकवचनं वर्तते अतित्वम् अत्यहम्। किं किमत्र प्रवर्तते? पश्यन्तु, सिद्धान्तः पठितः एव खलु अस्माभिः यत् सुप्रत्ययः यदा परतः भवति तदा युष्मद्शब्दवदेव रूपाणि। एवं खलु तत्र समस्यमाने द्विवेकत्ववाचिनि युष्मदस्मदि समासार्थः अन्यश्चेत् स्तः युवावौ त्वमावपि एवं खलु। किञ्च सुजस् ङेङस्सु परतः आदेशाः स्युः सदैव ते त्वाहौ यूयवयौ
तुभ्य मह्यौ तव ममावपि। एते परत्वात् बाधन्ते युवावौ विषये स्वके। त्वमावपि प्रबाधन्ते पूर्वविप्रतिषेधतः इति। आसु आसु विभक्तिषु तत्र बाधः भवति, परत्वात् वा पूर्वत्वात् वा। सम्यक्, अस्तु। तर्हि अतित्वम्, अति, अत्यहम् इत्यनयोः रूपयोः सिद्ध्यर्थं तु अत्र क्लेशः नास्ति। नाम समासानन्तरम् अतियुष्मद् इति शब्दः लब्धः भवति। तदनन्तरम् अत्यस्मद् इति च शब्दः लब्धः भवति। तत्र त्वाहौसौ इत्यनेन मपर्यन्तस्य त्व इति आदेशः भवति, अह इति च आदेशः भवति। एवं खलु। ङे प्रथमयोरम् इत्यनेन अम् इति भवति। अतः अतित्वम्, अत्यहम् इति तत्र, नाम अतित्वम्, अत्यहम् इति एतद्रूपद्वये तत्र परिवर्तनं नास्ति। एवं खलु। ततः द्विवचने मूलमपि पश्यन्तः गच्छामः। किमुक्तम्? अतित्वाम् अतिमाम् इत्यस्ति। एवं खलु। तत्र एतद् उभयत्रापि प्रथमविभक्तेः द्विवचनस्य रूपम् अस्ति इति अवधानं कर्तव्यं। वा न वा? परन्तु स्मरन्तु, पूर्वं नाम असमस्तपदस्य रूपं कथमासीत् प्रथमद्विवचने? युवाम्। अस्मद्शब्दस्य आवाम्। परन्तु अत्र तथा नास्ति। अत्र किं रूपम् अस्ति? अतित्वाम् प्रथमद्विवचने। अपरत्र किं रूपं भवति? अतिमाम् इति अस्ति। तर्हि कस्य अत्र प्रवृत्तिः भवति इति चेत्, अत्र विग्रहः कथम्? आदौ तु तदपि, नाम विग्रहं स्वीकुर्वन्तः अग्रे गच्छामः। त्वाम् अतिक्रान्तौ माम् अतिक्रान्तौ इति उभयत्रापि विग्रहः अत्र स्वीकर्तव्यः। अतः युष्मद् इति शब्दः, अस्मद् इति शब्दः च यः वर्तते, सः तु प्रकृते विग्रहवेलायाम् एकत्ववाचकः एव वर्तते। परन्तु समासानन्तरम् अति युष्मद् अत्यस्मद् इत्यवस्थायां प्रकृते तत्र त्व आदेशः अपि भवति, म इति आदेशः अपि भवति। एवं खलु। तत्र तदेव त्वमावेकवचने इत्यनेन त्व इति आदेशः अपि च म इति आदेशः क्रियते। कुतः? तदेव एकवचनत्वस्य एकवचने परतः एव इति अर्थस्तु तत्र न स्वीक्रियते। एकत्वविशिष्टार्थवाचकत्वं स्वीक्रियते। तच्च विग्रहवेलायाम् अत्र एकत्वविशिष्टार्थवाचकः अस्ति एव उभयत्रापि अत्र। अतः त्व इति आदेशः, म इति आदेशश्च भवति। दकारः यः अवशिष्टः भवति तस्य दकारस्य स्थाने आत्वं भवति। पररूपं सवर्णदीर्घादिकञ्च विधाय यथा त्वां माम् इत्यत्र अस्माभिः विहितं तद्वद् अत्रापि अतित्वाम् अतिमाम् इति रूपद्वयं सिद्धं भवति प्रथमकारिकायाः अनुसारमिदम्। यतोहि तत्र उक्तं समासार्थः अन्यसङ्ख्यश्चेत् स्तः युवावौ त्वमावपि। एवं किल। अतः त्वमौ अपि भवतः, युवावौ अपि भवतः। एवं किल। परन्तु तत्र द्विवचनस्य विषयः एषः वर्तते। तर्हि युवावौ कुतः न जातौ इति शङ्का जायते किल।
तदेतदर्थं न, यतोहि विग्रहवेलायां युष्मत्शब्दः अस्मत्शब्दः यः वर्तते सः शः शब्दः एकत्ववाचकः वर्तते। त्वां मां वा अतिक्रान्तः, न तु तत्र युवाम् आवां वा अतिक्रान्तः इति विग्रहस्तु न कृतः वर्तते। अतः नाम त्वमावपि नाम तदेव त्वमावेकवचने इत्यस्य एव सद्यः अत्र प्रसङ्गः वर्तते। एवं खलु इदानीं कारिकः स्वीकृत्य अत्र समन्वयनम् उदाहरणे नितान्तमपेक्षितम्, अन्यथा विग्रहः नाम कारिकार्थः दृढः दार्ढ्यं न गमिष्यति, किञ्च उदाहरणानामपि सिद्धिर्न भविष्यति। अतः द्विवचने किं नाम द्विवचने तद् त्वमावेकवचने इति द्विवचनं मया कस्य उच्यमानं वर्तते समासार्थस्य। अतः त्वमावेकवचने इति किञ्च द्वितीयायाञ्च इत्यनयोः अत्र प्रवृत्तिः भवत्येव। द्वितीयायाञ्च नाम तेन आत्वं तत्र भवति, एवं खलु। अतः तत्र अतित्वाम् अतिमाम् इति रूपं सिद्धं भवति। तत्र द्वितीया विभक्तिः यदा परतः भवति तदा युष्मशब्दः अस्मत्शब्दः यः वर्तते तस्य आकारान्तादेशः भवति इति च द्वितीयायाञ्च इत्यस्य अर्थः अस्माभिः दृष्टः एव। सम्यक्। अग्रे कथयति अतियूयम् अतिवयम् इत्यस्ति। इदानीम् अत्र अग्रिमश्लोकः स्मर्तव्यः। नाम एतत् प्रथमाविभक्तेः बहुवचनस्य वर्तते एतद् रूपद्वयमपि। मानवः तत्र किमुक्तं सूजसञ्ज्ञेङस्सु परतः आदेशाः स्युः तदैव ते के त्वाहौ यूयवयौ तुभ्यमह्यौ त्वमा तव ममौ इति। प्रकृते परत्वात् यूय इति आदेशः इति आदेशश्च भविष्यत्येव। प्रकृते तन्नाम नाम यूयवय इति यूयवयौ इति आदेशो भविष्यत्येव। नाम युवावौ इति वा अथवा त्वमावेकवचने वा इति न भविष्यति, एवं खलु। अतः यतोहि युवावादेशौ भिन्नौ यूयवयौ इत्येतौ आदेशौ च भिन्नौ। अतः अष्टाध्याय्याः क्रमे यूयवयोः विधानं पश्चात् वर्तते। अतः इदानीं बहुवचने अत्र यूयादेशः वयादेशः अपि केन यूयवयौ जसि इत्यनेन भविष्यत्येव। अतः रूपं किम् अतियूयम् अतिवयम् इति रूपद्वयं तत्र सिद्धं भवति बहुवचने अपि। यद्यपि सामान्ये अपि यूयं वयम् इत्येव रूपं सिद्धं भवति, प्रकृते अपि तद्वदेव रूपं भवति। तत्र विशेषेण परिवर्तनं न भवति, परन्तु प्रथमाविभक्तेः द्विवचने तु अस्माभिः परिवर्तनं दृष्टम् अतित्वाम् अतिमाम् इति। बहुवचने तथा नास्ति। बहुवचने तु परत्वात् यूयवयौ जसि इति प्रबाध्य एव प्रवर्तते समासार्थे अपि। समीचीनम्। एषा तत्र प्रथमा विभक्तिः सम्पन्ना। इदानीं तत्र द्वितीया विभक्तिविषये अग्रे उच्यते। तस्य रूपं कथयन्नस्ति मूलेव अतित्वाम् अतिमाम्। एषा द्वितीया अस्ति, एतत् स्मर्तव्यं। तत्र तर्हि प्रकृते पूर्वं किं रूपं पठितं त्वां मां तावदेव खलु। अतः प्रकृते तदेव त्वमावेकवचने इति भविष्यत्येव, यतोहि विग्रहवेलायाम् एकत्ववाचकः एव वर्तते, त्वं वा त्वाम् इति वा माम् इति वा। अपि च द्वितीयायाञ्च इत्यनेन आत्वं ङे प्रथमयोरम् इति च।
सर्वं भविष्यति, पूर्ववदेव रूपं भविष्यति। अतित्वाम् अतिमाम् इति रूपद्वयं समासे द्वितीयाविभक्तेः एकवचने सेत्स्यति। द्विवचने पूर्ववदेव अतित्वाम् अतिमाम् एतद् द्विवचनस्य रूपं वर्तते। क्व द्वितीयाविभक्तेः द्विवचनस्य रूपम्। अतः अत्र समासे द्वितीयाविभक्तेः एकवचने अपि अतित्वाम् अतिमाम् इत्येव, द्विवचने अपि अतित्वाम् अतिमाम् इत्येव। यतोहि तत्र एकत्ववाचित्वात्, एवं खलु, एकवचने इत्यस्य तादृश अर्थग्रहणात् विग्रहवेलायां यः वर्तते एकत्ववाचकः इति तम् आश्रित्य समासार्थे अपि तत्र नाम त्व आदेशः म च इति आदेशः दकारस्य आत्वं ज्ञप्रथमयोरम् इत्येतत् सर्वं भवत्येव। अतः अतित्वाम् अतिमाम् इति रूपं द्विवचने सिद्ध्यति। बहुवचने किञ्चन परिवर्तनं। पूर्वं किं रूपं साधितं? युष्मान् इति पुल्लिङ्गे साधितं। स्त्रीलिङ्गे किं साधितम्? अस्मान्। परन्तु अत्र तथा नास्ति। अत्र किम् अस्ति? अतित्वान् अतिमान् इति अस्ति। सम्यक्। तर्हि अतित्वान् अतिमान् इत्यत्र किं? नाम प्रकृते अपि तदेव त्वमावेकवचने इति भविष्यति। यतोहि विग्रहवेलायाम् अत्रापि विग्रहः कथं? त्वाम् अतिक्रान्ताः माम् अतिक्रान्ताः। द्विवचने च विग्रहः कथं? त्वाम् अतिक्रान्तौ माम् अतिक्रान्तौ, यस्य च रूपं साधितम् अस्माभिः। एकवचने च कथं? त्वाम् अतिक्रान्तं माम् अतिक्रान्तं। समासार्थविभक्तिविवक्षामादाय अत्र विग्रहः वक्तव्यः। द्विवचने त्वाम् अतिक्रान्तौ माम् अतिक्रान्तौ। बहुवचने त्वाम् अतिक्रान्तान् माम् अतिक्रान्तान्। एवं रीत्या अत्र विग्रहः कर्तव्यः। यतोहि द्वितीयाविभक्तेः प्रसङ्गः अस्ति अत्र। बहून् विषयान् आदाय अत्र अस्माभिः प्रवर्तनीयम्। अस्तु, तर्हि किमायातम्? अतित्वान् अतिमान् इति रूपद्वयं भवति, एवं खलु? तर्हि अत्र अतियुष्मद् अत्यस्मद् इति मूलशब्दस्तु सर्वत्र अपि समानः एव वर्तते खलु? अत्रापि तद्वदेव वर्तते। अतः प्रकृते तदेव ज्ञप्रथमयोरम् इति भविष्यति मपर्यन्तस्य, क्षन्तव्यः, त्वमावेकवचने इति भविष्यति मपर्यन्तस्य म इति आदेशः। नैव, त्व इति आदेशः युष्मद्शब्दे, अस्मद्शब्दे नाम अत्यस्मद्शब्दे म इति आदेशः। आत्वं पररूपम्, एवं खलु? किञ्च शस् प्रत्ययः परतः भवति, शसो न इति तद्विधानम् अपि अत्र प्रवर्तनीयम्। अतः अतित्वान् अतिमान् इति रूपद्वयम् अत्र भवति, एवं किल? तत्र शसो न इति सूत्रं पूर्वं पठितं खलु अस्माभिः? तस्य च अत्र विचारे सम्बन्धः नास्ति, नाम प्रत्यक्षसम्बन्धः नास्ति, परोक्षत्वेन तु वर्तते। यतोहि सः विषयः सप्तमीविभक्तेः एकवचनस्थः, एवं खलु? अतः बहुवचने युष्मान् अतियुष्मान् अत्यस्मान् इति न, अतित्वान् अतिमान् इति रूपं भवति। क्व? द्वितीयाविभक्तेः बहुवचने। सम्यक्। ततः उच्यते अतित्वया अतिमया। व्याख्यात्रा अत्र अविशेषात् किमपि नोक्तं वर्तते। यतोहि सर्वोऽपि सिद्धान्तः बोधितः, तत्सिद्धान्तं पुरस्कृत्य प्रवर्तताम्, एवं खलु? अतः प्रकृतेपि प्रथमकारिकानुसारं तदेव योचि, नाम अनयोः यकारादेशः स्यात् अनादेशे अजादौ परतः इत्युक्तम्।
तस्य प्रवृत्तिः अस्ति, दोषः नास्ति। तत्र एकत्वं वा बहुत्वम् इत्यादिकं किमपि न चर्चितं वर्तते। अतः यथावत् प्रवृत्तिः भविष्यति। अतः त्वाम् अतिक्रान्तेन माम् अतिक्रान्तेन एवं विग्रहः अत्र करिष्यते तृतीयान्ततया। अतित्वया अतिमया एवं खलु। तर्हि अत्र तदेव त्वमावेकवचने इति तु भविष्यति, परन्तु तस्य तु सम्बन्धः अस्ति एव। योचिति एकः पृथक् विषयः यः पूर्वं पठितः, नाम अत्र यकारादेशः भविष्यति। अन्ते युष्मदशब्दस्य यः दकारः वर्तते तस्य दकारस्य स्थाने यकारः भविष्यति। पूर्वं पठितमस्ति अस्माभिः, त्वया मया इति रूपं सम्यक्तया साधितं वर्तते। अतः प्रकृते अपि अतित्वया अतिमया इति रूपद्वयम् अनायासं सिद्ध्यति। एवं खलु। ततः द्विवचने अतित्वाभ्याम् अतिमाभ्याम् अत्र भेदः अस्ति। पूर्वं किं रूपं पठितं? युवावौ द्विवचने इत्यनेन युवाभ्याम् आवाभ्याम् इति युवावौ इति आदेशो दृष्टौ खलु। परन्तु प्रकृते विग्रहवेलायाम् एकत्ववाचकः वर्तते कः? युष्मत् शब्दः, अस्मत् शब्दश्च। एवं खलु। अतः प्रकृते त्वमावेकवचने इत्यनेन त्व इति म इति च आदेशः भविष्यति म पर्यन्तस्य। एवं खलु। अपि च तत्र त्व इति म इति आदेशः जातः खलु। तदनन्तरं युष्मदस्मदोरणादेशे एतेन आत्वं करिष्यते। कस्य स्थाने? दकारस्य स्थाने। सवर्णदीर्घः भविष्यति। अतित्वा अतिमा ततः भ्यामि सति, नाम भ्यां तु पूर्वमेव स्वीकर्तव्यः। अतित्वाभ्याम् अतिमाभ्याम्। अत्र विग्रहः कथं? त्वाम् अतिक्रान्ताभ्यां माम् अतिक्रान्ताभ्याम् एवं विग्रहः कर्तव्यः। अतः उभयत्रापि अतित्वाभ्याम् अतिमाभ्याम् इति रूपद्वयं सिद्ध्यति। एवं खलु। बहुवचनमागच्छन्तु, किं तत्र उच्यते? अतित्वाभिः अतिमाभिः। अत्रापि त्वमावेकवचने इत्यस्य प्रवृत्तिः भविष्यत्येव। एवं खलु। यतोहि विग्रहवेलायाम् एकत्वविशिष्टवाचकः वर्तते कः? युष्मशब्दः, अस्मत्शब्दश्च। विग्रहः कथं? त्वाम् अतिक्रान्तैः माम् अतिक्रान्तैः इत्येवं रीत्या विग्रहः भविष्यति। अतः तत्र त्वादेशः म इति च आदेशः युष्मदस्मदोरणादेशः इत्यनेन आत्वं यथा पूर्वं पठितमेव। अतः अतित्वा अतिमा इति लप्स्यते भिसि परतः। एवं खलु। सस्य ऋत्वविसर्गे सति अतित्वाभिः अतिमाभिः इति तृतीयाविभक्तेः बहुवचने उभयत्र रूपद्वयं ज्ञेयं। सम्यक्। चतुर्थी विभक्तेः एकवचने पूर्वं कथं रूपं निर्मितं? तुभ्यं मह्यम्। अत्रापि विकारः अथवा विशेषः नास्ति। अत्रापि अतितुभ्यम् अतिमह्यम् इत्येवं रीत्या रूपद्वयं साध्यते। एवं खलु। तत्र तुभ्यमह्यौ ङै इति द्वितीयकारिकानुसारं किमुक्तं तत्र? तदेव सुजस् ङेङस्सु परतः आदेशाः स्युः सदैव ते। अतः एते तु परतः प्रबाध्य एव प्रवर्तन्ते। सम्यक्। अत्र त्वमावेकवचने युवावौ द्विवचने इति प्रबाध्य परतः अनयोः प्रवृत्तिः भवति।
यदि समासार्थः विग्रहे युष्मदस्मदशब्दौ द्वित्वविशिष्टवाचकौ स्तः तर्हि, अन्यथा त्वमावेकवचने इति तु पूर्वविप्रतिषेधात् बाध्यते इति स्मर्तव्यं, न विस्मर्तव्यम्। अतः एव त्वमावेकवचने इत्यस्य प्रवृत्तिः अत्र न भवति। अतः रूपद्वयं किम्, अतितुभ्यम् अतिमह्यम् इति सिद्ध्यति। सम्यक्। ततः बहुवचने पूर्ववदेव अतित्वाभ्याम् अतिमाभ्यां तत्र त्वमावेकवचने इति भविष्यति। युष्मदस्मदोरणादेशे इत्यनेन आत्वादिकं विधाय पूर्ववदेव रूपं भविष्यति। एवं खलु। ततश्च अतितुभ्यम् अतिमह्यम् इति एकवचनम्, अतित्वाभ्याम् अतिमाभ्याम् इति द्विवचनं। बहुवचने पूर्वं किं रूपं साधितम्? अस्मभ्यं, युष्मभ्यम् अस्मभ्यं, क्व चतुर्थी विभक्तौ बहुवचने, एवं खलु। तर्हि तत्र कथयति अतित्वभ्यम् अतिमभ्यं। नाम अत्र तदेव त्वमावेकवचने इति प्रवृत्तिः भविष्यत्येव, एवं खलु। ततः भ्यसोभ्यम् इत्यपि भविष्यति। तत्र भ्यं वा भवतु अभ्यं वा भवतु, उभयतापि विग्रहे सति अतित्वभ्यम् अतिमभ्यम् इति रूपं लप्स्यते। एवं खलु। अत्र यथा पूर्वमेव वर्तते। अग्रे कथयति ङसीभ्यसः। उदाहरणानि उच्यन्ते। नाम ङसि परतः किम् उदाहरणं भवति, भ्यसि च परतः किम् उदाहरणं भवति इति अग्रे कथयन्नस्ति। वस्तुतः ङसि परतः तत्र अतित्वत् अतिमत् अतिमत् अत्र अभिप्रायः एषः यत् पूर्वमस्माभिः किं रूपं साधितं, त्वत् युवाभ्यां युष्मत्, एवं खलु। त्वत् युवाभ्यां युष्मत्, बहुवचने युष्मत् इति खलु रूपं साधितं। तत्र भवन्तः स्मरेयुः ङसि इत्येतस्य स्थाने तत्र कः आदेशः विहितः, एकवचनस्य च आभ्यां पञ्चमी एकवचनस्य अत् स्यात् इति। तदनन्तरम् अग्रेव पञ्चम्याः अत् आभ्यां पञ्चम्याः भ्यसः अत् स्यात् इति भावः। अर्थात् अतित्वत् अतित्वत् त्वमावेकवचने इति तु भविष्यत्येव, परन्तु एकवचने यः ङसि अस्ति तस्य स्थाने अत् इति भविष्यत्येव। यतः सप्तमाध्यायस्य प्रथमपादस्य सः विषयः। एवमेव पञ्चम्या अत् इत्यनेन सूत्रेण बहुवचने भ्यासः स्थाने अपि अत् भविष्यत्येव। द्विवचने तु विशेषः नास्ति, तत्र तु पूर्ववदेव अतित्वाभ्याम् अतिमाभ्याम् इति रूपद्वयं भविष्यति इति अस्य अभिप्रायः अत्र कथनस्य। नाम ङसिभ्यसोः। अतः अतित्वत् अतित्वत् वस्तुतः कथं वक्तव्यम्, अतित्वत् अतित्वाभ्याम् अतित्वत्, एवम् एषा पञ्चमी भवति अतियुष्मदशब्दस्य। अत्यस्मदशब्दस्य अतिमत् अतिमाभ्याम् अतिमत्। अर्थात् एकवचने बहुवचने च समानमेव रूपं भवति, तत्र रूपभेदः नास्ति। भ्यामि तु प्राग्वद् भवति इत्युक्तं, तच्च उक्तमेव, तत्र परिवर्तनं नास्ति। एवञ्च अग्रे अतितव अतिमम इति अस्ति। तव ममौ ङसि, एवं खलु। अत्र त्वमावेकवचने इति पूर्वविप्रतिषेधेन प्रबाध्य
तव ममोऽसि सत्यं तव ममोऽसि इत्येव प्रवर्तते। अतः अत्र अतितव अतिमम, यथा तव मम इति रूपद्वयं पूर्वं साधितं तद्वदेव इदं रूपद्वयमपि अत्र भवति। षष्ठीविभक्तेः एकवचनमिदं वर्तते। आम्, द्विवचने तु विशेषः अस्ति। तत्र त्वमावेकवचने इत्यस्य प्रवृत्तिः भविष्यति। अन्यानि कार्याणि तु पूर्ववत्। नाम षष्ठी द्विवचने कुतः? यतोहि तत्र बाधः नास्ति। एवं खलु, तत्र प्रथमाध्यायस्य विषयः अस्ति कः? युष्मदस्मद्भ्यां सोष् इति वा? नैव, इति एकवचनस्थः विषयः अस्ति। सः एकवचने प्रवृत्तिम् अर्हत्येव। अतः प्रकृते रूपं किं साधितम्? अतित्वयोः अतिमयोः। आं, सत्यं। त्वादेशः मादेशश्च भविष्यति। ततश्च योचि इत्यनेन सूत्रेण दकारस्य यकारः भविष्यति, तावदेव। ओस् परतः अस्ति एव। अतः अतित्वयोः अतिमयोः युवयोः आवयोः इतिवत् युवावौ द्विवचने तु न भविष्यति। कुतः? यतोहि एकत्वविशिष्टार्थवाचकः वर्तते सर्वत्रापि विग्रहे। एवं किल? तत्र तत्र विग्रहः अपि ज्ञेयः। एतावता साधितेषु रूपेषु विग्रहाः कथं? चतुर्थी एकवचने कथं? त्वां मां वा अतिक्रान्ताय, द्विवचने त्वां मां वा अतिक्रान्ताभ्यां, बहुवचने त्वां मां वा अतिक्रान्तेभ्यः, षष्ठी एकवचने त्वां मां वा अतिक्रान्तस्य, द्विवचने त्वां मां वा अतिक्रान्तयोः। तत्र वयं स्मः षष्ठी द्विवचने। तत्र रूपद्वयं साधितम् अतित्वयोः अतिमयोः। सम्यक्। बहुवचने किं रूपं साधितं पूर्वं? युष्माकम् अस्माकं, परन्तु प्रकृते त्वमावेकवचने इत्यस्य प्रवृत्तिः भविष्यत्येव, यतोहि बाधकं किमपि नास्ति। साम आकम् इति विषयस्तु प्रथमाध्यायस्थः। अतः अतित्वाकम् अतिमाकम् इति रूपम् अत्र भविष्यति। नाम मपर्यन्तस्य त्व इति आदेशः म इति च आदेशः भविष्यति। अतः अतित्वाकम् अतिमाकम् इति बहुवचने रूपं भविष्यत्येव। सम्यक्। ततः सप्तमी विभक्तेः एकवचनस्य रूपद्वयं लिखति किम्? अतित्वयि अतिमयि इत्यस्ति। त्वयिमयि इति यथा साधितं तद्वदेव अत्र। यतोहि त्वयिमयि इत्यनयोः विषये तत्र बाधकत्वं नास्ति किमपि। त्वमावेकवचने इति भविष्यत्येव। सम्यक्। किञ्च योचि इत्यनेन यकारः लप्स्यते एव, पूर्वदेव रूपाणि भविष्यन्ति, रूपद्वयं लप्स्यते त्वयि मयि इति च। द्विवचने पूर्वदेव अतित्वयोः अतिमयोः अतित्वाकम् अतिमाकम् इत्यत्र व्याख्याता किञ्चन कथयन् अस्ति। किं कथयति तत् पश्यामः। कथयति, ननु साम आकम् इति ससुट्कनिर्देशात् अन्यत्र आमः सुट्सम्भवः तत्रैव उक्तं, न चात्र सुट्सम्भाव्यते। इह युष्मदस्मतोः उपसर्जनत्वेन सर्वनामत्वाभावात्। सुटः सर्वनाम्नः परस्य विहितत्वादि चेत् मय्यवं, नाम पूर्वपक्षः अत्र उपस्थापितः वर्तते। एतत् पूर्वपक्षं श्रुत्वैव अग्रे गमिष्यामः। पश्यामः किं कथयति। कथञ्च अस्य समाधानाय अग्रे वदिष्यति। अस्तु, एतत् पूर्वपक्षपूर्वकम् अग्रिमे पाठे एव वयं पठिष्यामः। अतः यानि उदाहरणानि अत्र इमानि साधितानि तेषाम् एकवारं दृढीकरणं भवतु, पौर्वापर्यं च सम्यक्तया उपस्थापितं भवतु। श्लोकपुरस्सरम् एव यथा अस्माभिः सिद्धान्ताः अवगताः वर्तन्ते, अपेक्षितं चेत् ते सिद्धान्ताः पुनः एकवारं पठनीयाः। सम्यक्। अद्यतनपाठः अत्रैव उपसंह्रियते। मङ्गलं कुर्मः। मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीं विरच्यते। एवञ्च तत्र हलन्तपुल्लिङ्गप्रकरणस्य अस्माकं क्रमे
एषः ऊनपञ्चाशः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।